अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य मोल्दोवा, नॉर्थ मेसिडोनिया, रोमानिया इत्येतेषां यात्रार्थं कुर्यात् प्रस्थानम्। त्रयाणां देशानां शीर्षनेतृत्वेन सह व्यापारप्रविधिपर्यटननिवेशादिकं समेत्य अनेकेषु क्षेत्रेषु सहयोगवर्धनार्थं भवेत् चर्चा। गृहमन्त्री अमित शाहः अद्य कोलकातानगरे राज्यस्य विधिव्यवस्थास्थितेः कुर्यात् समीक्षाम्। अनेकासां परियोजनानाम् असौ कुर्यात् उद्घाटनं शिलान्यासं च। संसदः प्रावृट्सत्रात् पूर्वं प्रशासनेन अद्य सर्वदलीयम् उपवेशनम् आकारितम्। सर्वैः राजनीतिकदलैः सह संसदः सुचारुतया सञ्चालनक्रमे सहयोगपरा भवेत् चर्चा। ज़ंज़ीबार इत्यस्य राष्ट्रपतिः डॉक्टर हुसैन अली म्वेनी इत्यसौ अद्य नवदिल्ल्याम् उपराष्ट्रपतिं, विदेशमन्त्रिणं च सम्मिलेत्। द्विपक्षीयसम्बन्धानां समीक्षाभिः सह भविष्ये सहयोगवर्धनार्थं भवेत् तत्र चर्चा। ईरान संयुक्तराज्यामेरिकयोः मिथः परस्परं भीषणाक्रमणं प्रवर्तमानम्। ईरान देशेन संयुक्तराज्यामेरिकया सह जाता मध्यावधिसहमतिः निलम्बिता कृता। शान्तिपरा आशा सम्प्रति नास्ति कथमपि दृश्यमाना। फीफा इति विश्वचषकप्रतियोगिताक्रमे महास्पर्धा अद्य। निर्णायकस्पर्धायां स्पेन् अर्जेण्टीना इत्यनयोः दलयोः भवेत् साम्मुख्यम्। तत्रैव इङ्ग्लेण्ड् दलेन फ्रान्स् दलं 6-4 इति गोलाङ्कान्तरालेन पराजित्य आप्तं तृतीयं स्थानम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य आरभ्य 7 दिनानि यावत् पूर्ववर्ति यूरोपस्थदेशेषु रोमानिया, मोल्दोवा, नॉर्थ मेसिडोनिया इति देशत्रयस्य राजकीययात्रायां भवेत्। विदेशमन्त्रालयस्य अनुसारं राष्ट्रपतेः एषा यात्रा यूरोपवर्तिदेशैः समं व्यापारप्रविधिपर्यटनक्षेत्रेषु सहयोगं सुदृढयितुं महत्त्वपूर्णपदक्रमत्वेन सिद्ध्येत्। निजयात्रावधौ राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या तत्र मोल्दोवा इत्येतस्य देशस्य राष्ट्रपतिपदासीनया माया सेण्डु इत्येतया समं सम्मिल्य प्रतिनिधिमण्डलस्तरीयां वार्तां समाचरेत्। एतेन सह राष्ट्रपतिवर्या मोल्दोवा देशस्य प्रधानमन्त्रिणं, संसदः अध्यक्षं च सम्मिलेत् इति। संसदः प्रावृट्सत्रस्य समारम्भात् पूर्वं प्रशासनेन अद्य सर्वदलीयम् उपवेशनम् आकारितमस्ति। एतस्मिन् उपवेशने प्रशासनं सर्वेभ्यः राजनीतिकदलेभ्यः सदनयोः विधायि कार्यं निर्विघ्नतया सञ्चालयितुं सहयोगपरम् आग्रहं कुर्यात्। संसदः प्रावृट्सत्रम् ऐषमः 20 दिनाङ्कतः अर्थात् सोमवासरतः ऑगस्ट मासस्य 13 दिनाङ्कपर्यन्तं नियतमस्ति। एतस्मिन् सत्रे अनेकेषां महत्त्वपूर्णविधेयकानां विषये चर्चा स्यात्, अथ तेषाम् अभ्युपगमनस्य अपि सम्भावना भवेत्। शिवसेनास्थस्य उद्धवगणस्य 6 विद्रोहिसांसदानाम् एकनाथ शिन्दे गणे यः विलयः जातः तदर्थम् आधिकारिकस्वीकृतिं लोकसभाध्यक्षः ओम बिड़ला इत्यसौ प्रदत्तवान्। एतेन शिन्दे गणस्य लोकसभायां संख्या 13 अभवत्। तत्रैव टीएमसी दलात् पृथक् भूत्वा एनसीपीआई अर्थात् नेशनलिस्ट सिटीजन्स पार्टी ऑफ इंडिया इत्येतस्मिन् गणे विलयं प्राप्तवद्भ्यः 20 सांसदेभ्यः अपि लोकसभायां पृथक् आसनाय स्वीकृतिः लब्धा। एतस्मिन् क्रमे एनसीपीआई इत्येतस्मै पृथक् गणस्य योग्यता अपि प्राप्ता अभवत्। ज़ंज़ीबार इत्यस्य राष्ट्रपतिः डॉक्टर हुसैन अली म्वेनी इत्यसौ जुलाई मासस्य 17 दिनाङ्कतः भारतस्य 4 दिवसीयायाम् आधिकारिकयात्रायाम् अस्ति। शनिवासरे सायङ्काले नवदिल्लीं प्राप्तस्य तस्य भव्यं स्वागतं सम्पन्नम्।
स्वयात्रायाः तृतीये दिने अद्य राष्ट्रपतिः विनी इत्यसौ नवदिल्ल्याम् उपराष्ट्रपतिं सीपी राधाकृष्णन् वर्यं सम्मिलेत्। अथ द्विपक्षीयसम्बन्धानां समस्तपक्षेषु समीक्षां विधाय भविष्ये सहयोगस्य नवीनमार्गगवेषणेषु अपि चर्चां कुर्यात्। ततः डॉक्टर म्विनी इत्यसौ विदेशमन्त्रिणं डॉक्टर एस जयशंकरम् अपि सम्मिलेत्। विदेशमन्त्रालयस्य कथनमस्ति यत् इयं यात्रा द्विपक्षीयरणनीतिकसहभागितां सततं प्राप्यमाणायाः नवीनगतेः प्रतीकभूता अस्ति इति। अंतरिक्षक्षेत्रे भारतेन पुनरपि कीर्तिमानं स्थापितम्। हैदराबाद इत्यस्य नैजेन अंतरिक्षक्षेत्रीयेण स्काईरूट एरोस्पेस इत्याख्येन समवायेन श्रीहरिकोटातः स्वकीयस्य प्रप्रथमस्य ऑर्बिटल लॉन्च व्हीकल इति प्रक्षेपकविशेषस्य विक्रम-1 इत्यस्य सफलं प्रक्षेपणं कृतम्। एतेन अभियानेन भारतीयेन नैजसमवायेन अंतरिक्षक्षेत्रे महत्वपूर्णा उपलब्धिः समङ्किता। एतस्मिन् काले प्रधानमन्त्रिणा समग्रः अपि गणः दूरवाण्या वर्धापितः। इसरो इति भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य अध्यक्षः डॉक्टर वी नारायणन् वर्यः एतत् अभियानं विशिष्टम् ऐतिहासिकं च प्रतिपादितवान्। असौ कथितवान् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे मार्गदर्शने च भारतीयाः अन्तरिक्षक्षेत्रसम्बद्धाः कार्यक्रमाः कीर्तिं समर्जयन्ति। विशिष्य प्रथमे प्रयासे हि आप्ता एषा सफलता सम्पूर्णदेशाय गौरवविषयः अस्ति इति। Today achievement is a great achievement for the Indian space sector, and we have to really thank our Honorable Prime Minister of India, Sri Narendra Modi ji, for his visionary leadership and direction for taking the space program to much greater heights. The Skyroot Aerospace system started just 8 years back, and developing a orbiter launcher and making a successful mission in the first attempt. It's really a great achievement, great satisfaction for every one of our country. केन्द्रीय गृह सहकारिता मंत्री अमित शाहः पश्चिम बंगाल राज्यस्य त्रिदिवसीये प्रवासे अस्ति। प्रवासस्य द्वितीये दिने असौ सिलिगुड़ी स्थिते जुमागाछ बॉर्डर आउटपोस्ट इत्यत्र सीमा सुरक्षा बलस्य वीरैः सह संवादं कृतवान्। एतस्मिन् अवधौ केन्द्रीयमन्त्री 6,70,000,000 विभिन्नानां विकासपरियोजनानां शिलान्यासं लोकार्पणं च विहितवान्। सहैव बॉर्डर फेंसिंग इति सुरक्षा व्यवस्था बिन्दूनाम् अन्वीक्षणम् असौ कृतवान्। वॉच टावर इत्यत्र अपि असौ निरीक्षणम् अकरोत्। पादपारोपणं च विधाय वीरैः सह औपचारिके हाइटी इत्याख्ये कार्यक्रमे अपि असौ सम्मिलितः जातः। अमितशाहस्य एषः प्रवासः सीमासुरक्षार्थं नूतनापराधिकविधीनां क्रियान्वयनसमीक्षां जन्ममृत्युपञ्जीकरणप्रणाल्याः परिष्करणार्थं च महत्वपूर्णः कथ्यमानः अस्ति। सुरक्षा समवायानाम् अनुसारेण एषा यात्रा पश्चिम बंगाल राज्यस्य आंतरिक सुरक्षां सीमा प्रबन्धनं भविष्यकालीन समाह्वानानि आलक्ष्य केन्द्र प्रशासनस्य प्राथमिकताः अपि इंगयति इति। 270तमानां राष्ट्रीय चलचित्र पुरस्काराणां विजेतॄणां घोषणा शनिवासरे राष्ट्रीय संचार माध्यम केन्द्रेषु विहिता। ऐषमः बॉलीवुड इति गणस्य अभिनेता कार्तिकः आर्यन् अथ मलयालम भाषास्थ गणस्य अभिनेता ममूटी इत्यसौ श्रेष्ठाभिनेतृत्वेन पुरस्कृतौ। एतस्मिन् क्रमे अभिनेत्री यामी गौतमः आर्टिकल 370 इति चलचित्रार्थं श्रेष्ठाभिनेतृत्वेन घोषिता अभवत्। बहुमुख्यपात्रयुक्तं कल्की 2898 AD इति चलचित्रं संपूर्ण मनोरंजनकारी श्रेष्ठं फीचर फिल्म अर्थात कथा चलचित्रं घोषितं गतम्। राजकुमार रावेण अभिनीतं श्रीकांत आ रहा है सबकी आंखें खोलने इति चलचित्रं श्रेष्ठस्य हिंदी चलचित्रस्य पुरस्कारं प्राप्तवत्। पुष्पा 2 इत्येतदर्थं निर्देशकाय सुकुमाराय उत्कृष्टपटकथायाः राष्ट्रियं पुरस्कारं प्रदत्तम्। संगीतकारः शाश्वत सचदेवः आर्टिकल 370 इति चलचित्रे श्रेष्ठस्य संगीतनिर्देशनस्य पुरस्कारं प्राप्तवान्। श्रेष्ठायै प्रोडक्शन डिजाइन अर्थात निर्माण परिकल्पनायै कल्की 2898 AD इति चलचित्राय अथ स्त्री 2 इति चलचित्राय श्रेष्ठायै कोरियोग्राफी अर्थात नृत्य परिकल्पनायै पुरस्कारः प्रदत्तः।
ईरान संयुक्तराज्य अमेरिका देशयोः मिथः परस्परं भीषणाक्रमणं सततं प्रवर्तमानमस्ति। ईरान देशेन संयुक्तराज्य अमेरिका देशेन सह जाता मध्यावधिसहमतिः अधुना निलम्बिता कृता अस्ति। शान्तिपरा आशा तत्र कथमपि नास्ति दृश्यमाना। ऐषमः फीफा विश्वचषकप्रतियोगितायाः अन्तिमचरणे प्राप्ता अस्ति। प्रतियोगितायाः निर्णायिका महास्पर्धा अद्य चिरं रात्रौ स्पेन् अर्जेण्टीना इत्यनयोः दलयोः मध्ये स्यात्। बहुप्रतीक्षिता इयं हि स्पर्धा न्यूयार्क देशस्य प्रतिष्ठिते मेट्लाइफ इति प्राङ्गणे स्यात्। प्रतियोगितायां दलाभ्यां भव्यप्रदर्शनेन अस्यां स्थानं समर्जितम्। ओलंपिक प्रतियोगितायां पदक विजेत्री भारोत्तोलिका मीराबाई चानूः मुष्टिक्रीडिका लवलीना बोरगोहेनः च ग्लास्गो इत्यत्र ऐषमः राष्ट्रमण्डलक्रीडानाम् उद्घाटनसमारोहे भारतस्य ध्वजवाहिका अनुधावनदण्डवाहिका च भविष्यतः। भारतीय ओलंपिक संघस्य अध्यक्षपदासीना पीटी उषा शनिवासरे एतस्य आधिकारिकीं घोषणां कृतवती। कॉमनवेल्थ अर्थात राष्ट्रमण्डलस्पर्धानाम् उद्घाटनसमारोहः जुलाई मासस्य 23 दिनाङ्के आयोक्ष्यते। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् भवन्तः पश्यन्तु वार्तावल्याः प्रचारचलचित्रम् एतत्।